इस कार्यक्रम के पुण्यार्जक हैं श्री 1008 श्री दिगंबर जैन ज्ञानोदय महाअतिशयकारी तीर्थ क्षेत्र नारेली अजमेर राजस्थान। तीर्थ क्षेत्र वो है जो एक विश्व का बहुत बड़ा तीर्थ क्षेत्र बन रहा है। पहला तीर्थ क्षेत्र है जो बनने के पहले ही चालू है। हालांकि पूज्य गुरुदेव के द्वारा पहली बार आचार्य श्री ने कुंडलपुर के अंदर ये बात कही थी कि मैं तो नहीं पहुंच पा रहा हूं, लेकिन मुझे और पाटनी जी को बुला के कहा, मेरा आपको आदेश है ज्ञानोदय का पंथ कल्याणक आपको करना है। आचार्य श्री का आदेश रूप शब्द कहा था, मेरा आदेश है, मेरी आज्ञा है। अशोक पाटनी थे, मैं आहार करके आया था, उस समय कुंडलपुर की बात है। तो मैंने कहा जैसी आपकी आज्ञा हो, भावना तो सबकी है। तो उन्होंने कहा कि देखो मेरी हालत अभी ऐसी है कि मेरा पहुंचना संभव नहीं है। तो मैं उस तरफ आचार्य श्री ने बढ़ाया भी, लेकिन होनहार को कौन रोक सकता है। फिर जो घटित हुआ लौटना पड़ा। चिंता मत करो, आचार्य श्री की आज्ञा है, बहुत जल्दी जल्दी नंबर आने वाला है। हाँ, लाइन में है, लिस्ट में है, और फाइल भी नीचे नहीं है, फाइल भी ऊपर ही है। हाँ, तो बहुत जल्दी वो तो एक अलौकिक कार्यक्रम होगा, सारे विश्व का कार्यक्रम होगा, सारे भारतवर्ष कार्यक्रम होगा। और जिसकी मुझे आचार्य श्री ने आज्ञा दी हो उसके कार्यक्रम की तो फिर कहना ही क्या, वो तो चार चांद तो लगना ही लगना है। ह्रीं श्रीं क्लीं ऐं अरहं बं मं हं शं तं तं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमर्ते भगवते श्रीमद् जलनिस्नापमिति सा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलनिस्नापमिति सा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलनिस्नापमिति सा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलनिस्नापमिति सा। सकल भुवननाथं तद् सुरेन्द्रै रविष्टमाप्तं स्नातकं स्नाप्य यद्विश्वाराधना प्रभात भुक्ति सन्मुक्ति लक्ष्मी। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलनिस्नापमिति सा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलनिस्नापमिति सा। ॐ ह्रीं श्री विश्वादि वीरान्तान् जलनिस्नापमिति स्वाहा। ॐ ह्रीं रं सुंदर शरीर विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं सुगंधित बपु विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं सुद्रहित विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं मलमूत्रहित विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं हितमित वचन सहित विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं अतुलबल विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं श्वेतरक्त विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं अष्टाधिक सहत लक्षण विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं समचतुः संस्थान विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं आकाशगमन विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं वज्रशम नारसनन विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं स्वेच्छता विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं चतुर्मुख विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं दया दृष्टि विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं उपसर्ग रहित विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं कमलाहार रहित विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं संपूर्ण कला विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं नक्केश वृद्धि रहित विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं अपलक दृष्टि विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ह्रीं रं छाया रहित विशेषण युक्त श्री मुनीश्वतनाथ जिनेन्द्राय नमः। स्वामते स्वाहा। ॐ ओम ह्रीं अरं सर्वभाषा विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं मैत्री भाव विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं दिशा निर्मलता विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं निर्मल आकाश विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं सर्व ऋतु फलित विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं निर्मल भूमि विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं स्वर्ण कमल विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं सुगंधित पवन विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं जयध्वनि विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं गंधोदक वृष्टि विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं कंटक विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं पंच आश्चर्य विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं धर्म चक्र विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं अष्टमंगल विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं सिंहासन विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं भामंडल विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं छत्रत्रय विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं चतुष्षष्टि चामर विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं पुष्प वृष्टि विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं दुंदुभि विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं दिव्य ध्वनि विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अनंत ज्ञान विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अनंत दर्शन विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अनंत सुख विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अनंत बल विशेषण श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अवधि ज्ञान बुद्धि ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं मन प्रज्ञान बुद्धि ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं केवल ज्ञान बुद्धि ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं कोष्ठ बुद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं सभिन्न स्रोतत्व बुद्धि ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं दूर स्वादित्व बुद्धि ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं दूर स्पर्शत्व बुद्धि ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं दूर घ्राणत्व बुद्धि ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं दूरदर्शित्व बुद्धि ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं दूर श्रमणत्व बुद्धि ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं दस पूर्वित बुद्धि ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अष्टांग महानिमित्त बुद्धि ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं प्रज्ञाशम बुद्धि ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं प्रत्येक बुद्धि ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं बाधित बुद्धि ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अणिमा विक्रिया ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं लघ्वा विक्रिया ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। विक्रिया ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं लघ्वा विक्रिया ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति ओम स्वाहा। ह्रीं प्राप्ति विक्रिया ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं पराक्रम विक्रिया ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं ईशत्व विक्रिया ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं भाषित्व विक्रिया ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अप्रतिघात विक्रिया ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अंतर्ध्यान विक्रिया ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं कामरूप विक्रिया ऋद्धि श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं मेघधारा चाणिद्य श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं तंतु चाणिद्य श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं ज्योतिष चाणिद्य श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं नवस्थलगामी चाणिद्य श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं जल चाणिद्य श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं जंगा चाणिद्य श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं फल पुष्प चाणिद्य श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अग्निधूम चाणिद्य श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं ज्योतिष चाणिद्य श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं मरु चाणिद्य श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अग्रता प्रीत्य श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं दीप्तता प्रीत्य श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं तप्तता प्रीत्य श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं महाता प्रीत्य श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं घोर तप्रीत्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अरं घोर पराक्रम तप्रीत्युक्त श्री मनीश्वतनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं अघोर ब्रह्मचर्य तपरिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं हर मनवचन गायत्री गुरुद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं हर अमोर्ष औषधियुक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं हरम छल औषधियुक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं हरम जल्ला औषधियुक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं विप्रुष औषधियुक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं हरम सर्व औषधियुक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं हरम मुख निर्विसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं हरम दृष्टि निर्विसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं हरम दृष्टि विसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं हरम क्षीर स्राविरसिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं हरम मधुस्राविरसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं हरम अमृतस्राविरसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं हरम सर्पिस्राविरसिद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं हरम अक्षीण महानसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं हरम अक्षीण महानसृद्युक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शांति स्वाहा। ओम ह्रीं हरम अक्षीण महालय ऋद्धियुक्त श्री मनुष्यनाथ जिनेन्द्राय नमः। शांति स्वाहा। ह्रीं श्रीं क्लीं ऐं अर्हं वं मम हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झिं झिं छिं छिं द्रां द्रां द्रीं द्रीं द्रावै द्रावै नमोरुते भगवते श्रीमते। ओम ह्रीं क्रों मम पापम खंडय खंडय जय जय दय दय पच पच पाचय पाचय। ओम नमो अरम झम झीं छीं हम शा जम वम ह्रा या शा छां छीं छूं छे छै छों छों छम छा छीं ह्रां ह्रीं ह्रूं ह्रीं ह्रौ ह्रूं ह्रों ह्रं ह्रा द्रां द्रीं द्रावय द्रावय नमोरुते भगवते श्रीमते। ठाटा श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वायुष्माकं कार्यसिद्धार्थं सर्वमार्थं श्रीमद्भगवत् अर्ह सर्वक परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रावक श्रेष्ठ श्रीमान आदेश जी, श्रीमती शशिबाला जी, नितेश जी, भावना जी, अर्णव जी, नमिष्का जी, निवेश जी, नेहा जी, आहान जी, आर्जा जी, जतिन जी, पार जी, मेघा जी, प्रीति जी, आहरी जी, जतिन जी, ईरा जी, निशी जी, हार्दिक जी, बिहान जी, जैन समाज नजफगढ़ दिल्ली परिवार के लिए बहुत बहुत मंगलमय शुभकामना। श्रेष्ठ श्रीमान नीरज जैन, श्रीमती अंशु जैन, आतिश जैन, पर्व जैन, आगरा निवासना पूरे परिवार के लिए मंगलमय शुभकामना। जय प्रकाश जी जैन जन्मदिन की बहुत बहुत मंगलमय शुभकामना। जय प्रकाश जी के जन्मदिन की मंगलमय शुभकामना। निर्मला जी, पुष्पा विवाह मंगलमय। श्री राखी जी, मीतू जी, रितु जी, अलवर परिवार के लिए शुभकामना। श्रेष्ठ शशि जैन, नितिन जैन, चंद्रा जैन, प्रेम जैन, सीमा जैन, अन्या जैन, हिसार निवासना पूरे परिवार के लिए मंगलमय शुभकामना। शशि जी के लिए मंगलमय हिसार परिवार की शुभकामना। उमेश कुमार जी, सुशीला भाई जी जैन विवाह वर्षगांठ की मंगलमय शुभकामनाएं। सतीश जी, सागर निवासना, उमेश जी, सुशीला जी की विवाह वर्षगांठ मंगल शुभकामना। श्रेष्ठ माणक चंद जी, गौरव जी, प्रीति जी, पर्व जी, अदिति जी जैन जयपुर परिवार के लिए मंगलमय शुभकामना। श्रेष्ठ श्रीमा सुधा जी, शरद जी परिवार, सतना परिवार शुभकामना। पूजा जी, पत्नी अमित कुमार जी, कुशाल जैन, समाज परिवार दिल्ली के लिए शुभकामना। डॉक्टर मेघा जैन, डॉक्टर रोहित जैन, अभ्य जैन, अलवर परिवार के लिए शुभकामना। राजुल जी, पत्नी संदीप जैन, तनुज जैन, तेजी जैन, समाज परिवार भोपाल के लिए शुभकामना। अचिंत, सुचेता, मयंक, प्रिंसी, एसानी, अमित, सलोनी, अक्षय, आरुषि जैन दिल्ली परिवार शुभकामना। विजेता जैन के जन्मदिन की बहुत बहुत शुभकामना। हितेश जैन, श्रुति जैन, नोएडा निवास, अतुल कुमार जी पुत्र अनिल कुमार जी जैन फरीदाबाद परिवार की शुभकामना। प्रमिला जैन सिंह पत्नी प्रताप जी सिंह समर्पण भुवनेश्वर उड़ीसा परिवार शुभकामना। समस्त तीर्थरक्षक गोरक्षक विधानकर्ता वर्ग मंगल शुभकामना। श्री शांति भट्टारक पावन प्रसाद सद्धर्म श्रीवलायु आरोग्यश्वर अभिवृद्धिरस्तु सद्धर्म सस्य पर स्वर्ग प्रसन्ना। ओम वृषवाद श्री वर्धमान पर्यंत चतुर्विंशति अनंत भगवंता सर्वज्ञ परमंगल नामध्या समस्त शांतिरा परिवारी मित्र च सिद्ध्यं तन्वन्तु सद्धर्म कार्य मित्र च सिद्ध्यं प्रच्छन्तुना। ओम नमरते भगवते श्रीमते श्रीमत् पासितंगरा श्रीमद् रत्नतिरूपाय दिव्य तेजमूर्त प्रभा मंडल मंडिता द्वादश गण सतानंद चतुष्ट सहिताय समोसरण केवल ज्ञान लक्ष्य सुभिताय अष्टादश दोष रहिताय षड्चत्वार गुण सहिताय परमेष्टि परम पवित्राय सम्यक ज्ञान स्वयं सिद्धाय बुद्धाय परमात्मनि परम सुखाय त्रिलोक में व्याप्त अनंत संसार चक्र परिवर्तनाय अनंत ज्ञान दर्शन भी सुखदाय त्रिलोक विशंकराय सत्य ज्ञान ब्रह्मण भरत फणा मंडल मंडिताय ऋषि आरिका श्रावक श्राविका प्रमुख चतुर्संग उपसर्ग विनाशनाय घाति कर्म शंकराय अजरा अस्माकं समस्त सांतारा परिवार श्रावक श्रेष्ठ श्रीमान आदेश जी जैन, श्रीमती शशिबाला जी, नितेश जी, भावना जी, अर्णव जी, निमिष्का जी, निवेश जी, नेहा जी, आहन जी, अर्जा जी, जतिन पार जी, मेघा जी, प्रीति जी, आर्य जी, हरजी जी, बिहान जी, जतिन जी, ईरा जी, निशी जी, समस्त निजामगढ़ दिल्ली परिवार शुभकामना। श्रेष्ठ श्रीमान नीरज जी, श्रीमती अंशु जी, आदित्य जी, पर्व जी, आगरा परिवार के लिए मंगलमय शुभकामना। श्रेष्ठ जयप्रकाश जी को जन्मदिन की बहुत बहुत मंगलमय शुभकामना। निर्मला जी, पुष्पा, राखी जी, मीतू जी, रितु जी, अलवर परिवार शुभकामना। शशि जी, नितिन जी, जयचंदा जी, प्रेम जी, सीमा जी, अन्य जी, हिसार परिवार के लिए बहुत बहुत मंगल। उमेश कुमार, सुशीला जी के जन्मदिन की मंगलमय शुभकामना। सतीश जी, सागर निवासना पूरे परिवार के लिए मानक चंद जी, गौरव जी, प्रीति जी, परब जी, अतिथि जी, आदित्य जी, जयपुर परिवार के लिए तीर्थरक्षा गोरक्षा विधान करता, जिनका जन्मदिन उनके लिए शुभकामना, जिनकी विवाह वर्षगांठ उनकी शुभकामना, किसी पर रोगी दुखी किसी प्रकार से कष्ट में शीघ्र साथ की मंगल कामना, जो भी टीवी और व्हाट्सएप के माध्यम से ज्ञान दर्शन समस्त परिवार के लिए मंगल कामना। व्याधिम घनंतो व्याधिम घनंतो व्याधिम घनंतो। श्री जिन विश्वस्माकं सेवकानां सर्व दोष रोग शोक भय पीड़ा विनाशनम भवतु। ओम नमर्ते भगवते प्रक्षिणा सिद्धस्कमशा दिव्य तेज मूर्तये नमः। श्री शांतिनाथाय शांतिकराय सर्व विघ्न प्रनाशनाय सर्वप्रति विनाशनाय सर्पर्क छत्रभद्र विनाशनाय सर्वरिष्ट शांतिकराय ओम ह्रां ह्रीं ह्रूं ह्रौं राशे नमः। मम सर्वविघ्न शांतिं कुरु कुरु सपुष्टिं कुरु कुरु सपुष्टिं कुरु कुरु स्वाहा। मम कामं प्रतिकामं प्रतिकामं पापं वैरं च हानि बाह्य भयं सर्व शत्रु विघ्नं सर्वोपसर्ग सर्व विघ्नं राजभयं सर्व दुष्ट भयं सर्व सिंहादि भयं ग्रह भयं सर्व व्याधि डाम्रं च सर्व परिमंत्रं सर्व आत्मघातं परघातं च सर्व रोगं कुक्षिरोगं अक्षिरोगं शरीरोगं जयरोगं हृदयरोगं मधुरोगं कर्णरोगं पंकजरोगं कैंसर लंपी समस्त रोगं च सन्नर्मारि सर्वजस्सुगो महिष्मारि सर्वासधान विचित गोलपत्र पुष्प फलमारि सर्वाष्टमारि सर्व वैताल साकनी डाकनी भयानि सर्वेदनीयं सर्वोनियं सर्वासमारि। अस्माकं सर्वश्रेष्ठ आदेश जी, श्रीमती शशिबाला जी, नितेश जी, भावना जी, अर्णव जी, नमस्कार जी, निवेश जी, नेहा जी, आहन जी, आर्जव जी, जतिन जी, पार जी, मेघा जी, प्रीति जी, हरि जी, हार्दिक जी, बेहन जी, जतिन जी, ईरा जी, निशा जी, निशी जी, समस्त परिवार दिल्ली के शुभकामना। श्रेष्ठी नीरज जी, अंशु जी, आदित्य जी, परि जी, समस्त परिवार के सुख शांति समृद्धि आरोग्यता की मंगलकामना, व्यापार वृद्धि की बहुत बहुत मंगलमय शुभकामना पूरे परिवार के लिए। श्रेष्ठी जयप्रकाश जी जैन जन्मदिन की मंगलमय शुभकामना। निर्मला जी, पुष्पा जी, राखी जी, रितु मीतू जी, रितु जी, अलवा शशि जी, नितिन जी, चंदा जी, प्रेम जी, सीमा जी, अनन्या जी, हिसार परिवार शुभकामना। उमेश जी, सुशीला जी की विवाह वर्षगांठ की मंगल शुभकामना। सतीश जी, सागर परिवार, माणक चंद जी, गौरव जी, प्रीति जी, पर्व जी, आदित्य आदित्य जी, जयपुर परिवार के लिए मंगल शुभकामना। अशुभ करजन दुखानि अशुभ करजन दुखानि अशुभ करजन दुखानि दुष्ट अंकतान मंत्र तंत्र दृष्टि मिष्टि छल सिद्ध दोषान सर्व दुष्ट देव दाना भीम नहसिंह दोषान सराष्ट्रकली नाम जनित विषानि तर स्थावर जंगम रसिक सर्पादिक दोषान सर श्रेयांशपुत्र दोषान पर जन ज्ञानोदित छितनारी रस पुरुषितार्थम जगत पुरुषितार्थम समझ निर्वाण काना सन्न संपन्नार्थम चक्रम विक्रम सत्य तेज बल शौर्य शांति पूरा पूरा सर जीवानंद सर जनानंद सर भव्यानंद सर गोकुलानंद सर राजानंद सर ग्राम खेट करवट मट्ट पत्तणु संभानंद सर्वानंदम कुरु स्वाहा। यस्सुखं त्रिश्लोकेषु व्याधि वृषं भरतम अभ्यम चरण सहस्रस्तु विधेयते। श्री शांतिरस्तु श्रीमस्तु जयस्तु नित्यमारोग्यमस्तु समस्तांतर परिवल मंगलम तुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुल गोत्र धन्नानि सदा सन्तु सद्धर्म श्री बल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्रीं मरमस्य विद्या नमो हिंताणम रोम सर्व शांतिम कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं मरमस्य विद्या नमो हिंताणम रोम सर्व शांतिम कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं मरमस्य विद्या नमो हिंताणम रोम सर्व शांतिम कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं मरमस्य विद्या नमो हिंताणम रोम सर्व शांतिम कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं मरमस्य विद्या नमो हिंताणम रोम सर्व शांतिम कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं मरमस्य विद्या नमो हिंताणम रोम सर्व शांतिम कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं मरमस्य विद्या नमो हिंताणम रोम सर्व शांतिम कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं मरमस्य विद्या नमो हिंताणम रोम सर्व शांतिम कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्रीं मरमस्य विद्या नमो हिंताणम रोम सर्व शांतिम कुरु कुरु स्वाहा। आयुर्विलासं सकल सुफलवल्पं धीरं धीरं सर्वचिकित्सितं सिद्धिं वृद्धिं समृद्धि प्रदे प्रतापं कांतिं शांति समाधि वृत्तिता जगत्मां मुक्तां शांतिधारा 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 संपूजकानां प्रतिपालकनं समान तपोधनानां देशस्य राष्ट्रपुरस्य राज्ञा करोतु शांति भगवत् जिनेन्द्र करोतु शांति भगवत् जिनेन्द्र करोतु शांति भगवत् जिनेन्द्र। इस कार्यक्रम के पुण्यार्जक थे श्री 1008 श्री दिगंबर जैन ज्ञानोदय महाअतिशयकारी तीर्थ क्षेत्र नारेली अजमेर राजस्थान।